अथैकादशोऽध्यायः विश्वरूपदर्शनयोगः अर्जुन उवाच मदनो ग्रहाय परमम् गुह्यम् अध्यात्म संगीतम् यत्त्वयोक्तम् वचस्तेन मोहोऽयम् विगतो मम अर्जुन उवाच मदनुग्रहाय परमम् गुह्यमध्यात्मसंज्ञितम् यत्त्वयोक्तम् वचस्तेन मोहोऽयम् विगतो मम. Arjuna says, O Lord, by listening to your wisdom on the supreme secret of existence and glory, I feel that my delusion has disappeared. भवाप्ययो हि भूतानां श्रुतौ विस्तरशो मया त्वतः कमल पत्राक्षम् आहात्म्यमपि चाव्ययम् भवाप्ययो हि भूतानां श्रुतौ विस्तरशो मया त्वतः कमलपत्राक्ष माहात्म्यमपि चाव्ययम्. O Lotus-eyed Krishna, I have listened from you in detail about the creation and destruction of all living beings, also your inexhaustible greatness. एवमेतत् यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरम् पुरुषोत्तम एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरम् पुरुषोत्तम. O Parameshwar, Lord Supreme, though you are here before me, as you have been declared yourself, I wish to see the divine cosmic form of your Purushottama Supreme Being. मन्यसे यदि तच्छक्यम् मया द्रष्टुम् इति प्रभो
योगेश्वर योगेश्वर रततो मे त्वं रततो मे त्वं दर्शयात् दर्शयात् मानमव्ययम् मानमव्ययम् मन्यसे यदि तच्छक्यम् मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात् मानमव्ययम् O Prabhu, my Lord, if you think it is possible for me to see your cosmic then, please, O Yogeshwara, Lord of Yoga and all mystic powers, kindly show me that imperishable universal self. श्रीभगवानुवाच श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोत्थ सहस्रशः नानाविधानि दिव्यानि नानावर्णा कृतीनि च श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोत्थसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च Bhagavan says, Oh my dear Partha, behold now my hundreds and thousands of forms of infinite divine sort of infinite colors and shapes. Pashyadityan Vasorudran Ashwinau Marutastatha बहून्यदृष्ट पूर्वाणि पश्याश्चर्याणि भारत पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत Oh Bharata, see here the different manifestations of the Adityas, the Vasus, the Rudras, the Ashwins, the Marutas and all other gods behold my many wonderful forms which none has ever seen before. इहैकस्तं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यत् द्रष्टुमिच्छसि इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरम् मम देहे गुडाकेश यच्चान्यत् द्रष्टुमिच्छसि O Arjuna, see at once now
शक्यसे द्रष्टुम् शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् But you cannot see me without your own physical eyes. Let me give you the divine eyes. Behold my divine power and affluence. सञ्जय उवाच Sanjaya Uvacha एवमुक्त्वा ततो राजन् महायोगे श्वरो हरिः दर्शयामास पार्थाय परमं रूप मैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् Sanjaya said, O king, having spoken thus, the great lord of yoga, Mahayogeshwara, Hari showed to Arjuna his supreme cosmic form. अनेकवक्त्र नयनम् अनेकाद्भुत दर्शनम् अनेकदिव्या भरणम् दिव्यानेको व्यतायुधम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोऽव्यतायुधम् Infinite mouths and eyes without, infinite wonderful sights, infinite divine ornaments, with numerous divine weapons uplifted. दिव्यमाल्यां वरदरं दिव्यगन्धा नुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतोमुखम् Arjuna saw this universal form wearing divine garlands and clothing ornaments with celestial fragrance, wonderful, represented endless and with force on all sides. दिवि
दिवि सूर्य सहस्रस्य सहस्रस्य भवेद्युग भवेद्युग पदुत्थिता पदुत्थिता यदि भा सदृशी सा स्यात् सदृशी सा स्यात् भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासतस्तमहात्मनः If the thunder of 1,000 suns were to blaze all together, in the sky it would be like the splendor of that mighty being. तत्रैकस्थं जगत्कृत्स्नं प्रविभक्त मनेकदा अपश्यत् देवदेवस्य शरीरे पाण्डवस्तदा तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य